ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहं ज्ञानेन्द्रसापकोटा, श्री बाबडेश्वर संस्कृतमहाविद्यालयः पोरबन्दरं, तत्र व्याकरणविभागे अध्यापनरतः। इदानीम् अहं सिद्धान्तकौमुद्याः पञ्चसन्धिप्रकरणान्तर्गत प्रकृतिभावसन्धौ भवतां पार्श्वे काञ्चित् चर्चाम् उपस्थापयामि। तत्र तावत् प्रकृतिभावः सन्धिः नाम किम्? यत्र प्राप्तः सन्धिः न भवति इत्युक्ते प्रकृत्या एव तिष्ठति, स एव सन्धिः प्रकृतिभावसन्धिः नाम्ना गृहीतः। प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण यः प्रकृतिभावः विधीयते तस्य भागद्वयं कर्तुं शक्यते अस्माभिः। प्लुताश्रयप्रकृतिभावः, प्रगृह्याश्रयप्रकृतिभावश्च। प्रथमतः प्लुताश्रयप्रकृतिभावसन्धिं ज्ञातुम् अस्माभिः प्लुतप्रगृह्य अचिनित्यम् इति सूत्रस्य अर्थः ज्ञातव्यः। प्लुताः प्रगृह्याश्च वक्ष्यन्ते, तेचि परे नित्यं प्रकृत्याः स्युः इति वृत्तिः सिद्धान्तकौमुद्यां लिखिता। तत्र प्लुतसंज्ञकाः प्रगृह्यसंज्ञकाश्च ये सन्ति ते सर्वेपि अचिपरतः प्रकृतिभावेन तिष्ठन्ति, तेषां सन्ध्यादिकं न भवति इति तात्पर्यं। तत्र तावत् प्लुताश्रयप्रकृतिभावसन्धौ सर्वप्रथमम् इदं ज्ञातव्यं यत् प्लुतसंज्ञा केन भवति। तत्र प्लुतसंज्ञाविधायकानि कानिचन सूत्राणि वर्तन्ते। तत्र प्रथमं सूत्रं प्रत्यभिवादे शूद्रे। अशूद्रविषयप्रत्यभिवादे यद्वाक्यं तस्य टेः प्लुतः स्यात्, स च उदात्तः। इदं सर्वमपि प्लुतप्रकरणं वाक्यस्य टेः प्लुत उदात्तः इति अधिकारे वर्तते। अत एव यः कश्चिदपि प्लुतो विधीयते सः उदात्तः भवति, यश्च प्लुतः विधीयते सः वाक्यस्य टेः एव प्लुतः भवति। अतः उदाहरणेषु यत्र वाक्यं नास्ति, वाक्यत्वं न प्राप्तं, शब्द एव केवलं दृश्यते, तत्र वाक्यत्वसम्पादनाय एकतिङ्वाक्यमिति रीत्या कस्यचित् तिङः आदौ योजनम् अस्माभिरेव कर्तव्यं। प्रत्यभिवादो नाम विधिवद् अभिवादयमानं प्रति विधिवद् आशीर्वचनम्। अतः तादृशे विधिवत् प्रत्यभिवादे वाक्ये यदि शूद्रः विषयीभूतो नास्ति चेत् तत्र वाक्यस्य टी संज्ञकस्य प्लुतत्वं भवति। यथा आयुष्मान् भव देवदत्त। अत्र आयुष्मान् भव देवदत्त इति यद्वाक्यं तस्य वाक्यस्य टी वर्तते अचोन्त्यादिटि इति सूत्रेण दत्तशब्दघटकः तकारोत्तरवर्तिः अकारः। स एव टी संज्ञकः, तस्य प्लुतत्वम् उदात्तत्वं च विहितम्। एवं च एतस्य प्लुतसंज्ञायां जातायाम् एतस्माद् अचिपरतः यः प्राप्तः सन्धिः स न भवति प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावस्य विधानात्। एवं सर्वत्रापि प्लुतसंज्ञाविधायकेषु शास्त्रेषु प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण अचिपरतः प्रकृतिभावः विहितः इति ज्ञातव्यम्। अत्र आयुष्मान् भव देवदत्त इत्यस्मात् अग्रे अत्रागच्छ इति अचिपरतः प्लुतसंज्ञायां सत्यां प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावे देवदत्त अत्र इत्यत्र यः अकस्सवर्णे दीर्घ इति सूत्रेण दीर्घः प्राप्तः सः न भवति। एवं प्लुतसंज्ञाविधायकं द्वितीयं सूत्रं वर्तते दूरात् धूते च। दूरात् सम्बोधने यद्वाक्यं तस्य टेः प्लुतः स्यात्। सम्बोधनं नाम अभिमुखीकरणं। दूरतश्चेत् सम्बोधनं कर्तव्यं, तदा तत्र यद्वाक्यं प्रयुज्यते तस्य वाक्यस्य टेः प्लुतः स्यात्। यथा सक्तून् पिब देवदत्त। अत्र सक्तून् पिब देवदत्त शब्दे वाक्यस्य टी वर्तते दत्तशब्दघटकः तकारोत्तरवर्ती अकारः। सः वाक्यस्य टिः वर्तते। तस्य प्लुतत्वे जाते सक्तून् पिब देवदत्त इति प्लुतत्वं तत्र भवति। प्लुतत्वेन सह उदात्तत्वमपि तस्य भवति। तस्मात् अचिपरतः प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण नित्यं प्रकृतिभावे कृते सन्धिर्न भवति। एवं प्लुतसंज्ञाविधायकं सूत्रान्तरं हैहे प्रयोगे हैहयोः। है शब्दस्य हे शब्दस्य यदि प्रयोगः भवति चेत् तत्र है शब्दस्य हे शब्दस्य एव
प्लुतत्वं वक्तव्यं। यथा हे राम, रामहै इति अग्रे सूत्रमस्ति गुरोरनृतो नन्त्यस्याप्येकैकस्य प्राचां। दूराद्धूते यद्वाक्यं तस्य हृद्भिन्नस्य अनन्तस्यापि गुरोर्वा प्लुतः स्यात् इति वृत्तिः। दूरतः यदि सम्बोधनं कर्तव्यं तस्य वाक्यस्य अन्त्यस्य तु टी भागस्य प्लुतसंज्ञा भवत्येव दूराद्धूते च इति सूत्रेण, परन्तु अनेन सूत्रेण अनन्त्यस्यापि प्लुतसंज्ञा क्रियते। अनन्तस्य कस्य? गुरोः। यथा देवदत्त इति शब्दे दकारोत्तर एकारः वाक्यस्य टी नास्ति, तथापि दीर्घञ्च इति सूत्रेण गुरुसंज्ञकत्वात् तस्य प्लुतत्वं भवति। दत्त इत्यत्र संयोगे परे संयोगो गुरु इति सूत्रेण गुरुत्वं दत्त इति दकारोत्तर अकारस्य आयाति, अतएव देवदत्त इत्यत्र देवदत्त इत्यपि भवति। अपि शब्देन दूराद्धूते च इति सूत्रेण या वाक्यस्य टे प्लुतसंज्ञा तस्याः समुच्चयः क्रियते, नो चेत् बाधा स्यात्। अतः अत्र समुच्चयो भवति, इत्युक्ते अन्त्यस्यापि प्लुतत्वं भवति, अनन्त्यस्यापि प्लुतत्वं भवति। एवम् अन्त्यस्य अनन्त्यस्य च यौगपद्येन प्लुतत्वं न स्यात्, तदर्थं सूत्रे एकैकस्य इति उक्तम्। एकैकस्य इत्युक्तौ पर्यायः सर्वेषां लभ्यते। यत्र तु ऋकारः स्यात् तत्र गुरुत्वे सत्यपि अनन्त्यस्य प्लुतत्वं न भवति। यथा कृष्ण इत्यत्र ककारोत्तर ऋकारस्य षण इति संयोगे परतः सति गुरुत्वं तु भवति, अनन्त्यस्य तादृशस्य गुरोरनृतो इति सूत्रेण प्लुतत्वं न भवति। अग्रिमं सूत्रं प्लुतविधायकम् अप्लुतवदुपस्थिते इति वर्तते। उपस्थितशब्दः अवैदिक इति शब्दपरः, इत्युक्ते उपस्थितशब्दस्य अवैदिकः इति अर्थो वर्तते। तस्मिन् परतः प्लुतः अप्लुतवद् भवति इति सूत्रार्थः। यथा सुश्लोक इति, अत्र सुश्लोक इति शब्दे अकारः प्लुतः वर्तते, तस्मात् इति शब्दे परतः अप्लुतवत्वं विधीयते। सुश्लोक शब्दस्य प्लुतत्वं प्राप्तं, परन्तु तस्य अप्लुतवत्वविधानेन सुश्लोक इति यः ककारोत्तरवर्ती अकारः तस्य प्लुतत्वम् अप्लुतवद् भवति। अप्लुतवद् भावेन सुश्लोके इति गुणो भवति, प्लुतत्वे तु गुणो न स्यात्। ई चाक्रवर्मणस्य इदमपि सूत्रम् अप्लुतवद् भावं कर्तुं वर्तते। चाक्रवर्मणः आचार्यः, तस्य मते ईकारः प्लुतः अप्लुतवद् भवति। एवं च चिनुहि इति इत्यत्र चिनुहि इति ईकारस्य या प्लुतसंज्ञा विहिता तत्र अप्लुतवद् भावेन चिनुहि इति इत्यत्र अकस्सवर्णे दीर्घ इति सूत्रेण दीर्घीकृते चिनुहीति इति रूपं सिद्ध्यति। एवम् अस्माभिः प्लुताश्रय प्रकृतिभावसन्धिः दृष्टः। इदानीं प्रगृह्याश्रय प्रकृतिभावसन्धिः, तत्र तावद् ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रं प्रथमम्। ईद् इति तपर वर्तते, अतएव दीर्घ इकारः गृहीतव्यः। ईद् अन्तम् ऊद् अन्तम् एदन्तं च द्विवचनं प्रगृह्यं स्यात्। उदाहरणं पश्यामः। हरि एतौ विष्णु इमौ गङ्गे अमु इत्येतेषु उदाहरणेषु क्रमेण ईकारोकार इकाराः द्विवचनसंज्ञकाः। अन्तातिवच्च इति सूत्रेण तेषां परावधिवद्भावात् व्यपदेशीवद्भावेन च तदन्तत्वं तेषां भवति। अतएव ईदन्तं द्विवचनं हरिघटक ईकारः, ऊदन्तं द्विवचनं विष्णुघटकः उकारः, एदन्तं द्विवचनं गङ्गे घटकः एकारः। तथा च ईदन्तम् उदन्तम् एदन्तं च यद्द्विवचनं तस्य प्रगृह्यसंज्ञा, इत्युक्ते हरिघटक इकारस्य प्रगृह्यसंज्ञा, विष्णुघटक उकारस्य प्रगृह्यसंज्ञा, गङ्गे घटक एकारस्य प्रगृह्यसंज्ञा। एवम् एतेषां प्रगृह्यसंज्ञायां जातायां तेभ्यः परतः यदि अच वर्तते चेत् तेषां सन्धिर्न भवति। प्लुतप्रगृह्य अचिनित्यमिति सूत्रेण प्रकृतिभावात्। अत्रापि हरि एतौ इत्यत्र इको एणचि इति सूत्रेण प्राप्तः यण् न भवति। विष्णु इमौ इत्यत्रापि इको एणचि इति सूत्रेण प्राप्तः यण् न भवति। गङ्गे अमु इत्यत्र यचो यवायावः इति सूत्रेण प्राप्तः अयादेशः न भवति। अग्रिमं सूत्रं वर्तते अदसोमात्। अदशब्दसम्बन्धी मकारात् परौ ईदुतौ प्रगृह्यौ स्तः। अमि ईशा इति उदाहरणम्। अमि इति यः शब्दः सः अदशब्दात् निष्पन्नः। अदशब्दसम्बन्धी मकारः
अमिघटकमकारः तस्मात् परः यः ईकारः सः प्रगृह्यसंज्ञकः भवति। अतएव अमिघटक ईकारः प्रगृह्यसंज्ञकः जातः। तस्मात् ईशाघटक ईकारे परतः प्राप्तः संधिः यः दीर्घसन्धिः अकस्सवर्णे दीर्घ इति सूत्रेण सः न भवति। कथं? प्लुतप्रगृह्य अचिनित्यमिति सूत्रेण तस्य नित्यं प्रकृतिभावः जातः। अग्रिमं सूत्रं वर्तते शे इति। शे इत्येतत् यः शब्दः सः प्रगृह्यसंज्ञः स्यात्। अस्मे इन्द्रा बृहस्पति इति उदाहरणं वर्तते। सुपां सुलुक् पूर्वसवर्णात् छेया डाड्या याजालः इत्यनेन सूत्रेण अत्र अस्मत् शब्दात् परतः या चतुर्थी विभक्तिः तस्याः चतुर्थ्याः शे इत्ययम् आदेशः कृतः। अतएव अस्मे इति रूपं जातमस्ति। तत्र एकारः यः अस्ति सः शे शब्दः वर्तते। तस्य प्रगृह्यसंज्ञायाम् इन्द्रा बृहस्पति इत्यत्र ईकारे परतः प्रकृतिभावे जाते सन्धिर्न भवति। अग्रिमं सूत्रं निपात एकाजनाङ् इति। एकोज निपातः आङ्वर्जः प्रगृह्यः स्यात्। एकाजरूप निपातः प्रगृह्यसंज्ञा भवति, परन्तु आङ् एकाज वर्तते तथापि तस्य प्रगृह्यसंज्ञा न भवति। यथा उदाहरणं वर्तते इ इन्द्र इति। इ शब्दः निपातः वर्तते। तस्य इन्द्रशब्दघटक इकारे परतः प्रगृह्यसंज्ञायां सत्यां प्लुतप्रगृह्य अचिनित्यमिति सूत्रेण प्रकृतिभावे जाते अकस्सवर्णे दीर्घ इति सूत्रेण प्राप्तः दीर्घः न भवति। एवम् उ उमेश इत्यत्रापि बोद्धव्यम्। अग्रिमं सूत्रम् ओत् इति वर्तते। ओदन्तो निपातः प्रगृह्यः स्यात्। यथा अहो ईशा इति। अहो इति यः शब्दः सः ओदन्तः वर्तते। तस्य ओदन्तस्य अहो इति शब्दस्य ईशाघटके अग्रिमं सूत्रम् ओत् इति वर्तते। वृत्तिः अस्ति ओदन्तो निपातः प्रगृह्यः स्यात्। ओकारान्तः यः निपातः सः प्रगृह्यसंज्ञको भवति। यथा अहो ईशा इति। अत्र अहो इति यः शब्दः अस्ति सः ओकारान्तः निपातसंज्ञकश्च वर्तते। अतएव तस्य प्रगृह्यसंज्ञायाम् ईशाघटक इकारे परतः प्रकृतिभावेन सन्धिर्न भवति। एवम् अग्रिमं सूत्रं सम्बुद्धौ शाकल्यस्य तावनार्षे इति। सम्बुद्धिनिमित्तक औकारो वा प्रगृह्य अवैदिक इतौ परे इति वृत्तिः। अवैदिके इति शब्दे परतः सम्बुद्धिनिमित्तकः यः औकारः तस्य प्रगृह्यसंज्ञा भवति। यथा विष्णो इति। अत्र विष्णुशब्दः यः अस्ति सः सम्बुद्धिनिमित्तकः औकारो अस्ति। अत्र विष्णुशब्दघटकः यः औकारः सः सम्बुद्धिनिमित्तकः औकारो वर्तते। तस्य प्रगृह्यसंज्ञायाम् इति शब्दे परतः सन्धिर्न भवति, प्रकृतिभावः जायते। अग्रिमं सूत्रमस्ति उञः इति। उञ इतौ वा प्रगृह्यसंज्ञा स्यात्। उञ इति निपातः वर्तते, तस्य यकारस्य इत्संज्ञा, अतएव प्रयोगे उ इत्येव शब्दः लभ्यते। उदाहरणं वर्तते उ इति। अत्र उ शब्दः उञशब्दः वर्तते। तस्मात् इति शब्दे परतः प्रगृह्यसंज्ञायां जातायाम् उ इति रूपं भवति, परन्तु इदं सूत्रं विकल्पेन प्रगृह्यसंज्ञां करोति। अतएव प्रगृह्यसंज्ञाया अभावे उ इति इत्यत्र इकोणचि इति सूत्रेण यणीकृते विति इत्यपि रूपं बोद्धव्यम्। अग्रिमं सूत्रम् उ इति वर्तते। अनेन सूत्रेण उञः इतौ दीर्घोनुनासिकः प्रगृह्यश्च उ इत्ययमादेशः क्रियते। उ इति इत्यत्र उ इति सूत्रेण दीर्घ अनुनासिकः प्रगृह्यश्च उ इत्याकारकः आदेशो भवति। एवं च तत्रापि प्रगृह्ये जाते उ इति भवति। अनेनापि सूत्रेण विकल्पेन तथा क्रियते। अतः तदभावपक्षे इकोणचि इति सूत्रेण विति इत्यपि रूपं भवति। एवं च उ इति विग्रहे त्रीणि रूपाणि। उञः इति सूत्रेण प्रकृतिभावे कृते उ इति एकम्, उ इति सूत्रेण दीर्घेरुनासिके प्रकृतिभावे च कृते उ इति द्वितीयं रूपम्। एवं च उभयोरपि अभावे अभावपक्षे विति इति तृतीयं रूपम्। अग्रिमं सूत्रं वर्तते मय उञ वो वा। मयः परस्य उञो वो वा। मय इति प्रत्याहारो वर्तते। उञ इति निपातः अस्ति। तस्य वः भवति विकल्पेन अचिपरतः। उदाहरणं वर्तते किम् उ उक्तम्। किम् इति यः शब्दः तत्र शब्दे यः मकारो वर्तते सः मयपदवाच्यः। ततः उञः उकारो वर्तते। तस्मात् अचिपरतः उक्तं घटक उकारे परतः
मय उयो वो वा इति सूत्रेण विकल्पेन उयः उकारस्य स्थाने वकारे आदेशे कृते किं भुक्तम् इति रूपं भवति। सूत्रमिदं विकल्पेन प्रवर्तते, अत एव किमु उक्तम् इत्यपि रूपं बोद्धव्यम्। अग्रिमं सूत्रमस्ति इदुतौ च सप्तम्यर्थे। सप्तम्यर्थे पर्यवसन्नं यदि-दन्तम् उदन्तं च तत्प्रगृह्यं भवति। यथा उदाहरणं सोमो गौरी अधिश्रिता इति। अत्र गौरी अधिश्रित इत्यत्र गौरी घटकः इकारः सः गौर्याम् इति वक्तव्ये प्राप्तः गौरी घटकः इकारः। उदाहरणं वर्तते सोमो गौरी अधिश्रिता इति। अत्र गौरी शब्द घटकः यः इकारः अस्ति तस्मात् अधिश्रित घटकः यः अकारः तयोः इकोणचि इति सूत्रेण यण् प्राप्नोति, परन्तु इदु च सप्तम्यर्थे इति सूत्रेण प्रगृह्यसंज्ञायां प्रकृतिभावे च कृते सोमो गौरी अधिश्रिता इत्यत्र यण् न भवति, अपितु प्लुतप्रगृह्याचिनित्यम् इति सूत्रेण प्रकृतिभाव एव भवति। एवं मामकी तनु इति इत्यत्रापि बोद्धव्यम्। एवं प्लुताश्रय प्रकृतिभावसन्धिः प्रगृह्याश्रय प्रकृतिभावसन्धिश्च अस्माभिः निरूपितः। इदानीं ह्रस्वसमुच्चित प्रकृतिभावसन्धिः निरूप्यते। तत्र इको सवर्णे साकल्यस्य ह्रस्वश्च इति प्रथमं सूत्रं। पदान्ता इकः सवर्णे अचि परे प्रकृत्यासुर ह्रस्वश्च वा। उदाहरणं वर्तते चक्री अत्र इति। चक्री इति दीर्घ इकारः, तस्मात् अत्र इति अकारः परतः अचि परतः अस्ति। चक्री इति इकारस्य तालुस्थानम्, अत्र घटक अकारस्य कण्ठस्थानम्, अत एव सवर्णसंज्ञायाः प्रश्नः एव नास्ति। एवं च सवर्णसंज्ञाया अभावे असवर्णे अचि परतः पदान्तः यः इक् चक्री घटक इकारः तस्य ह्रस्वः जातः, चक्री इति ह्रस्वः, ह्रस्वे कृते सति प्रकृतिभावश्च जातः। एवं च चक्री अत्र इति ह्रस्वसमुच्चितप्रकृतिभावः, तत्र यण्सन्धिर्न भवति। विकल्पेन सूत्रमिदं प्रवर्तते, अत एव चक्र्यत्र इति यण्घटितमपि रूपं साधु एव भवति। अस्मिन् सूत्रे निषेधवार्तिकं वर्तते न समासे। समासघटक इकः पदान्तस्य असवर्णे अचि परतः प्रकृतिभावो न भवति। यथा वाप्यस्व इति। वापि इति इक् वर्तते, तस्मात् अश्वघटक अकारः असवर्णः इक्, तस्मिन् परतः इको सवर्णे साकल्यस्य ह्रस्वस्य इति सूत्रेण ह्रस्वसमुच्चितप्रकृतिभावः प्राप्तः। तस्य न समासे इति वार्तिकेन वाप्याम् अश्वः इति सप्तमी समासस्य सत्वात् वाप्यस्वः इति यण्घटितमेव रूपं साधु भवति। अत्र सहसुपा इति सूत्रेण समासः। एवं द्वितीयं निषेधवार्तिकमपि वर्तते सिति च इति। सित् प्रत्यये परतः प्राप्तः यः प्रकृतिभावः सः न भवति। यथा पार्श्वम् इति रूपम्। अत्र परशुशब्दात् पर्श्वाणस् वक्तव्यः इति वार्तिकेन णस् प्रत्यये कृते णकारस्य इत्संज्ञायां सकारस्य च इत्संज्ञायाम् अ इति अवशिष्यते। परशु अ। णकारस्य इत्संज्ञायां सत्याम् आदिवृद्धौ पार्शु अ इति स्थितिः वर्तते। तस्यां स्थितौ इकोणचि इति सूत्रं बाधित्वा इको सवर्णे साकल्यस्य ह्रस्वस्ति इति ह्रस्वसमुच्चितप्रकृतिभावः प्राप्तः। तस्य प्रकृतिभावस्य सिति च इति वार्तिकं निषेधं करोति। एवं च यणि कृते पार्श्वम् इति रूपं सिद्धं भवति। द्वितीयं सूत्रं वर्तते ऋत्यकः इति। पदान्तस्य अकः ऋत्यपरे ह्रस्वो वा भवति, स च प्रकृत्या। यथा उदाहरणं ब्रह्मा अग्रे ऋषिः। अत्र ब्रह्मा इति आकारः पदान्तः वर्तते, अक्पदवाच्यः आकारः वर्तते। तस्य ऋषिघटकऋकारे परतः प्रकृतिभावो भवति, ह्रस्वश्च भवति। एवं च ब्रह्मा इति आकारस्य ह्रस्वे कृते ब्रह्म इति ह्रस्वाकारः, प्रकृतिभावे च कृते ब्रह्म ऋषि इति रूपं जातं। विकल्पेन सूत्रं प्रवर्तते, अत एव ब्रह्मर्षि इत्यपि रूपं वक्तव्यम्। एवम् अस्माभिः प्रकृतिभावसन्धिरपि निरूपितः। इदानीं हल् सन्धिस्तावत् प्रारभ्यते। सर्वप्रथमं हल् सन्धौ श्चुत्वप्रकरणमस्ति। तत्र षकारस्य चु शब्दपदवाच्यस्य च छ ज झ ञ इति शब्दसमुदायस्य च विधानात् श्चुत्वसन्धिः इति एतस्य नाम वर्तते। तत्र सूत्रं वर्तते स्तोः श्चुनाश्चु। सकारतवर्गयोः सकारचवर्गाभ्यां योगे षकारचवर्गौ स्तः इति वृत्तिः। अणजित् सवर्णस्य च प्रत्यय इति सूत्रेण ग्राहितशक्त्यनुसारं तु शब्दपदवाच्याः तथ दधन। एवं चु शब्दपदवाच्याः च छ ज झ ञ एवं च सकारतवर्गयोः
शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति सूत्रार्थः समपद्यत। उदाहरणं वर्तते हरिस् शेते इत्यत्र हरिस् इति दन्त्यः सकारः, तस्मात् शेते इति तालव्यः उष्मा अग्रे वर्तते। तस्य योगे चुत्वेन दन्त्यस्य शकारस्य तालव्ये शकारे जाते हरिष्येते इति तालव्यद्वयघटितं रूपं साधु भवति। एवं रामस् चिनोति इत्यत्रापि दन्त्यः सकारः, तस्य दन्त्यस्य सकारस्य चिनोति घटकचकारे परतः चवर्गेण योगः जातः, अतः एव दन्त्यस्य सकारस्य तालव्यः शकारः जातः। एवं च रामश्चिनोति इति तालव्यघटितं रूपम्। एवं सत् चित् इत्यत्र चकारे परतः तवर्गस्य तकारस्य चवर्गे जाते तकारस्य स्थाने चकारः जातः। एवं च सच्चित् इति रूपं सिद्ध्यति। सार्ङ्गिन् जय इत्यत्र नकारः दन्त्यः वर्तते, तस्मात् जय इति चवर्गस्य योगे सार्ङ्गिन् जय इति चवर्गघटितं रूपं साधु भवति। अस्य निषेधकं सूत्रं शादिति वर्तते। शात्परस्य तवर्गस्य च्युत्वं न स्यात् इत्यर्थः। उदाहरणं वर्तते विश् न इति। विश् घटकः यः सकारः, तस्मात् नकारे परतः तवर्गस्य योगो वर्तते, शकारेण सह स्तोश्चुनाश्च इति सूत्रेण च्युत्वं प्राप्तं, परन्तु शात्परस्य तवर्गस्य च्युत्वं न भवति इति सूत्रेण निषेधे कृते च्युत्वाभावे सति विष्णः इति नकारघटितम् इत्युक्ते दन्त्यघटितमेव रूपं साधु भवति, तत्र च्युत्वं न भवति। एवं प्रश्न इत्यत्रापि एवं च्युत्वसन्धिः अस्माभिः निरूपितः। इदानीं ष्टुत्वसन्धिः सूत्रं वर्तते स्तोः। इदानीं ष्टुत्वसन्धिः सूत्रं वर्तते ष्टुनाष्टुः। स्तोः इति उपरिष्टात् अनुवृत्तमस्ति, अतः सूत्रस्य अर्थः भवति सकारतवर्गयोः शकारटवर्गाभ्यां योगे शकारटवर्गौ स्तः इति। एवं च उदाहरणमस्ति रामस् षष्ठ इति। अत्र रामस् घटकः यः सकारः सः दन्त्यः वर्तते, तस्मात् अग्रे मूर्धन्यः षकारः परतो वर्तते। तस्य योगे जाते सति रामस् घटकसकारस्य मूर्धन्ये जाते रामषष्ठ इति मूर्धन्योष्माघटितं रूपं साधु भवति। एवं रामष्टीकते इत्यत्रापि रामस् इति दन्त्यस्य मूर्धन्यः, पेष्टा इत्यत्रापि पेष् इति मूर्धन्येन सह ता इति तकारस्य योगे तकारस्य टवर्गे जाते पेष्टा इति रूपं सिद्धम्। एवं तत् टीका इत्यत्र पूर्वस्य दन्त्यस्य मूर्धन्ये जाते तट्टीका इति रूपं भवति। चक्रिन् ढौकसे इत्यत्रापि पूर्वस्य तवर्गस्य ष्टुत्वे जाते चक्रिन् ढौकसे इत्येव रूपं सिद्धं भवति। अस्य निषेधकसूत्रं न पादान्तात् टोरनाम् इति। पदान्तात् टवर्गात् परस्यानामः स्तोष्टुर्न स्यादिति। अत्र पदान्तटवर्गात् परस्य स्तोः ष्टुर् न भवति, परन्तु पदान्तटवर्गात् परतः यदि नाम अस्ति चेत् तस्य ष्टुत्वं भवत्येव। अत्र अनामः इति सूत्रे केवलं नाम शब्दस्यैव निषेधः कृतः, परन्तु अनाम नवति नगरीणाम् इति वाच्यम् इति वार्तिकेन नाम शब्देन सह नवति नगरी इति शब्दयोरपि निषेधः कृतः। अतः नाम शब्दे नवति शब्दे नगरी शब्दे च परतः अस्य निषेधस्य प्रवृत्तिर्न भवति इत्युक्ते तत्र णत्वं भवत्येव। पूर्वं तावत् निषेध्यविषयीभूतम् उदाहरणं पश्यामः। षट् सन्त इत्यत्र षट् इति टवर्गः, ततः सकारो वर्तते दन्त्यः, तस्य योगे षट् सन्त इत्यत्र ष्टुनाष्टु इति सूत्रेण ष्टुत्वं प्राप्तं, परन्तु षट् इति टकारः पदान्तटवर्गः, तस्मात् सन्तघटकः सकारः तस्य योगो वर्तते, अत एव ष्टुत्वं निषिध्यते न पदान्तात् टोरणाम् इति सूत्रेण। ष्टुत्वाभावे षट् सन्त इत्येव रूपं सिद्धं भवति। यत्र तु नामशब्दः वर्तते तत्र अनेन सूत्रेण ष्टुत्वं न निषिध्यते इत्युक्ते तत्र ष्टुत्वं भवति। यथा षट् अग्रे नाम इति शब्दः वर्तते, तत्र ष्टुत्वे कृते षण्णाम् इति भवति। नगरी शब्देपि षण्नगर्यः
नवतिशब्देपि षण्णवतिः इति रूपं ष्टुत्वघटितमेव भवति। ष्टुत्वस्यैव निषेधकं सूत्रम् इतोपि एकं वर्तते तोहोषि इति। तवर्गस्य षकारपरे ष्टुत्वं न भवति इति सूत्रार्थः। तत्र उदाहरणं वर्तते सन् षष्ठ इति। सन् इति नकारः तवर्गः, तस्मात् षकारः परतः षष्ठघटकः षकारो वर्तते। तस्मिन् परतः तोहोषि इति सूत्रेण प्राप्तस्य ष्टुत्वस्य निषेधात् सन् षष्ठ इत्येव रूपं सिद्धं भवति। एवम् अस्माभिः ष्टुत्वसन्धिः निरूपितः। इदानीं जस्त्वसन्धिः। मुख्यं सूत्रं झलां जष्वन्ते इति वर्तते। एकमेव सूत्रम् अत्र प्रकृते उदाहृतं। पदान्ते झलां जसः स्युः इति सूत्रस्य वृत्तिः। वाक् ईस इत्यत्र पदान्तझल् वर्तते, वाग्घटकः ककारः। तस्य जस्त्वे कृते ज व ग ड द इति पञ्चवर्णाः प्राप्नुवन्ति। तेषु आन्तरतम्यात् ककारस्य स्थाने गकारः जातः कण्ठस्थानकत्वात्, अतः एव वागीशः इति रूपं सिद्धं भवति। एवम् अन्यान्यपि उदाहरणानि अन्वेष्टव्यानि। इदानीम् अग्रिमं वर्तते सूत्रम् अनुनासिकसन्धिविधायकं यरोनुनासिके नुनासिको वा इति। अस्मिन् अनुनासिकसन्धौ इदमेकं सूत्रं प्रत्ययभाषायां नित्यमिति एकं वार्तिकं। यरः पदान्तस्य अनुनासिके परे अनुनासिको वा स्यादिति वृत्तिः। पदान्तस्य यरः इति अन्वयः कर्तव्यः। पदान्तः यदि यर् तस्मात् अनुनासिके परतः वर्तते चेत् अनुनासिको भवति। कस्य? पदान्तस्य यरः। एतद् मुरारी इत्यत्र एतद् घटकः यः दकारः सः पदान्तः यर् वर्तते। तस्मात् मुरारी घटके मकारे अनुनासिके परतः एतद् घटकदकारस्य स्थाने अनुनासिकसंज्ञावन्तः बहवः शब्दाः वर्तन्ते। स्थानेन्तरतम इति सूत्रेण तादृशस्यैव अनुनासिकस्य अत्र आदेशता वक्तव्या, यः अत्यन्तं सदृशतमः स्यात्। अतः एव एतद् मुरारी इत्यत्र दकारस्य लृतुलसानां दन्ता इति दन्तस्थानकत्वात् दन्तस्थानिकः यः कश्चित् अनुनासिकः स एव आदेष्टव्यः। अतः एव दन्तस्थानिकः नकार एव अत्र आदिश्यते। एवं च एतन् मुरारी इति रूपं सिद्धं भवति। सूत्रमिदं विकल्पेन प्रवर्तते। अतः एव भाषायां प्रत्यये परतः नित्यमेव यथा स्यात् तदर्थं वार्तिकम् अस्ति। अत्र प्रत्ययभाषायां नित्यमिति वार्तिकस्य उदाहरणं वर्तते तन्मात्रं चिन्मयम्। तन्मात्रम् इत्यत्र मात्रस्प्रत्ययः अस्ति। तत्र तद् इति दकारात् मात्रस्प्रत्ययघटके मकारे अनुनासिके परतः अनुनासिके कृते तन्मात्रमिति एकमेव रूपं भवति। एवम् अनुनासिकसन्धिः अपि अस्माभिः निरूपितः। अग्रिमं सूत्रं तोर्लि इति वर्तते। अनेन सूत्रेण परसवर्णसन्धिः विधीयते। सूत्रस्य वृत्तिः तवर्गस्य लकारे परे परसवर्णः स्यादिति। तवर्गः तथ दधन एतस्य लकारे परतः परसवर्णः भवति। उदाहरणमस्ति तत् अग्रे लयः। अत्र तवर्गः तकारः, तस्य लय इति लकारः। अत्र तवर्गः तद्घटकः दकारः, तस्य लयघटके लकारे परतः तोर्लि इति सूत्रेण परसवर्णे कृते दकारस्य लकारे कृते तल्लयः इति रूपं सिद्धं भवति। अग्रिमः सन्धिः पूर्वसवर्णसन्धिः। तत्र तावत् उदस्थास्तम्भोः पूर्वस्य इति एकं सूत्रं, झयोहोन्यतरस्याम् इति द्वितीयं सूत्रं। प्रथमं तावत् उदस्थास्तम्भोः पूर्वस्य इति सूत्रं विचारयामः। उदः परयोः स्थास्तम्भोः पूर्वसवर्णः स्यात्। उत्थानमिति उदाहरणम्। उत् अग्रे थानम् इति वर्तते। तत्र उद् इति शब्दः तस्मात् स्थानम् इति स्थाशब्दः, तथैव उद् स्तम्भनम् इत्यत्र उद् इति शब्दात् स्तम्भशब्दः। तस्मिन् परतः स्थास्तम्भोः पूर्वसवर्णः इति सूत्रेण स्थाशब्दस्य स्तम्भशब्दस्य च सम्पूर्णस्य पूर्वसवर्णः प्राप्नोति। परन्तु आदेः परस्य इति सूत्रम् अत्र प्रवर्तते। एवं च परस्य यद्विहितं तत्तस्यादेर्बोध्यमिति परस्य स्तम्भशब्दस्य स्थाशब्दस्य च यः पूर्वसवर्णः सम्पूर्णस्य प्राप्तः तस्य सम्पूर्णस्य पूर्वसवर्णः न भवति, अपितु तस्य आदेः एव
अवयवस्य पूर्वसवर्णः भवति इति आधेयपरस्य इति सूत्रेण नियम्यते। एवं च स्तम्भघटकसकारस्य स्थाघटकसकारस्यैव पूर्वसवर्णे कर्तव्ये तत्र कः पूर्वसवर्णः स्यात्? पूर्वं तावत् उद् इति दकारो वर्तते, तस्य सवर्णसंज्ञावन्तः यावन्तोऽपि वर्तन्ते ते सर्वेपि सकारस्य स्थाने प्राप्नुवन्ति, परन्तु आन्तरतम्यात् थकार एव भवति। अत्र आन्तरतम्ये बाह्यप्रयत्नपर्यन्तं गमनं कर्तव्यं भवति। एवं च सकारस्य स्थाने थकार एव विधीयते। सकारस्य थकारस्य च बाह्यप्रयत्नसाम्यात्। एवं च उद् थ थानम् इति रूपं भवति। अग्रिमं सूत्रं वर्तते झयो होन्यतरस्याम्। अनेनापि सूत्रेण जयापरस्य हस्य वा पूर्वसवर्णः विधीयते, विकल्पेन पूर्वसवर्णः। उदाहरणं वर्तते वाग् हरि इत्यत्र वाग् इति गकारः जयपदवाच्यः, तस्मात् हरिघटके हकारे परतः पूर्वसवर्णे कृते हकारस्य स्थाने तादृश एव आदिष्टव्यः यः पूर्वस्य सवर्णः स्यात्। पूर्वः गकारः, तस्य सवर्णाः कख ङाः इमे सर्वे वर्तन्ते। सर्वेपि प्राप्ताः आन्तरतम्यात् बाह्यप्रयत्नपरीक्षायां घकार एव प्राप्तः। अतएव वाग् हरि इत्यत्र घकारे कृते, हकारस्य स्थाने घकारे कृते वाग्घरि इति रूपं सिद्धं भवति। सूत्रमिदं विकल्पेन प्रवर्तते, अन्यतरस्यां शब्दः सूत्रे विकल्पार्थकः, अतः वाग् हरि इत्यपि रूपं साधु भवति। एवम् अस्माभिः अस्मिन् पाठ्यांशे प्रकृतिभावसन्धिः, तत्र प्लुताश्रयप्रकृतिभावसन्धिः, प्रगृह्याश्रयप्रकृतिभावसन्धिः, ह्रस्वसमुच्चितप्रकृतिभावसन्धिः इति प्रकृतिभावसन्धित्रयं श्रुतं। तदनन्तरं हल्सन्धौ श्चुत्वसन्धिः स्तोश्चुनाश्चु इति सूत्रेण विधीयमानः, ष्टुत्वसन्धिः ष्टुनाष्टुः इति सूत्रेण विधीयमानः, जस्तुसन्धिः झलां जश्वन्ते इति सूत्रेण विधीयमानः, अनुनासिकः सन्धिः एवं परसवर्णसन्धिः पूर्वसवर्णसन्धिश्च व्याख्यातः। अत्र तावत् हल्सन्धौ पूर्वसवर्णसन्धिं यावत् वयं प्राप्ताः। अग्रिमे पाठ्यांशे हल्सन्धेः अवशिष्टं प्रकरणं विचारयिष्यामः। नमस्कारः।